जीवात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगमिदां नेता प्रधानः पुरुषेश्वरः ज्ञानसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुभूतादिर्निधिरव्ययः सम्भवो भावनोपत्ता प्रभवः प्रभुरीश्वरः स्वयंभूष्यम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विदाता दातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टास्तविस्तस्तविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतक्तः प्रभूतस्त्रिकबुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् शूरेशः शरणं शर्म विश्वरेतः प्रजाभवः अहः संवत्सरो व्यालः प्रत्यः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धः सर्वाभिरक्षितः वृषा कपिलमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमनः सत्यः समात्मा सन्निधः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रू विश्वयोनिःशुचिश्रवः अमृतः शाश्वतः स्थाणुर्वराराहो महातपः सर्वगः सर्वविद्वानुर्विश्वसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंश्रश्चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता जगदाधिजः अनोघो विजयो चेता विश्वयोगिः पुनर्वसुः उपेन्द्रो वामनः शुचिरुज्जितः अतीन्द्रः सङ्गः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यस्तथा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनुर्केशवपुः श्रीमान् अमेयात्मा महादिदृक् महेश्वासो महीपत्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचित्र मनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः